हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 49तमं दिनम्. We will start with the Laghu Pariksha 9 answer reviews. So this is the syllabus here. Yaro anunasike anunasiko va kharicha viramavasanam vavasane torli udastastambhoho purvasya tasmadituttarasya आदेहे परस्य झरो झरि सवर्णे झयो होन्यतरस्य षष्छोटि चत्वममिति वाच्यं वार्तिकम्. So in case if you are trying it from YouTube, you can pause at here and you can get ready for this and attempt the exam, then continue with the answer reviews. So you can find the question paper in the description of this video. Alright, now let's start with the answer review. Okay, the first question here. Jhayo होन्यतरस्याम इत्यत्र हः इत्यस्य विभक्तिः का? So it is tritiya, no, it's a shashti vibhakti, so I made it wrong here. It's a shashti vibhakti because the hakara becomes the sthani. Because of shashti it becomes sthani. So it's wrongly given here. It's a shashti here. And the adehe parasya ityetat sutram kimartham? Udaharanam kim? अत्र आदेः परस्य इत्येतद् आदेशे विधाने एकं सूत्रं तत्र चत्वारि सूत्राणि सन्ति तत्र इत्येतदेकं सूत्रं तत्र स्थानिनः आदिवर्णस्य आदेशः भवति इति आदिवर्णस्य स्थाने आदेशः भवति इति सूचयितुम् आदेः परस्य सूत्रं तत्र उदाहरणम् उत्थानम् इति उदाहरणं तत्र उद् प्लस् स्थानं तत्र स्थानम् इति स्थानि भवति तत्र स्थानम् इत्यत्र आदिवर्णः सकारः तस्मिन् स्थाने तकारादेशः भवति अतः तत्र आदेः परस्य इत्येतस्य सूत्रस्य कार्यं भवति. अनन्तरम् अपदान्तस्थले अनुनासिकसन्धेः उदाहरणं किम्? अत्र अनुनासिकसन्धिः सर्वदा पदान्ते एव भवति. अपदान्ते द्वित्र एव दृश्यते तदपि अत्र प्रत्यये यत्र यत्र प्रत्यययोजनं भवति तत्र अनुनासिकसन्धिः अपदान्तस्थले भवितुम् अर्हति इति दृष्टम्. तत्र प्रत्यययोजने इति तत्र प्रत्ययद्वयमेव दृश्यते मयट् मात्रच् इति प्रत्ययद्वयं तत्र एव तादृशम् अनुनासिकसन्धिः पदस्य मध्ये भवितुम् अर्हति. तत्र उदाहरणं मृण्मयः अथवा तन्मात्रं तत् सर्वम् उदाहरणं भवति. अनन्तरं मृण्मय इत्यत्र नत्वं कथं? वस्तुतः तत्र नत्वं न भवति तद् अस्माभिः दृष्टं किमर्थमिति. अतः मृण्मय तदेव रूपं भवति तत्र. अनन्तरं जगन्माता उत जगन्माता किं साधु? अत्र तत् कार्यं यदस्ति तद् वैकल्पिकं कार्यम्. अत्र वैकल्पिककार्यम् इति कारणेन तत्र उभयस्य अपि साधुत्वं भवति. अतः जगन्माता तथा जगन्माता उभयमपि साधु. अनन्तरं षण्णाम् इत्यस्य सूत्रसहितां प्रक्रियां लिखत. I think this is quite popular, especially if you take any hal sandhi. Shannam is frequently asked question. It is okay. Shashnam, shadnam, shadnam, shannam. I think this you can write, and you should also write sutrams in the between. And avasana sanya vidhayakam sutram kim? Viramo avasanam. And chartva sutrani likhata. Tatra sutradvayam kharicha vavasane. Kharicha ityetat padante chartvam vavasane. क्षम्यतां खरिचा इति अपदान्ते चर्त्वं वावसाने इत्येतद् पदान्ते चर्त्वम्. अनन्तरं खरिचा इत्यत्र अनुवृत्तयः काः? अत्र झलाम् अनन्तरं चर् इति द्वे अनुवृत्ति स्तः. अनन्तरं विद्वान् लिखति इत्यत्र सूत्रसहितां प्रक्रियां दर्शय. अत्र विद्वान् लिखति इति अन्तिमं रूपं तत्र प्रक्रिया दर्शनीया. अत्र प्रश्नाः सन्ति वा? चिद् प्लस् मयम् इत्यत्र प्रकृतवचने मयट् इत्यनेन सूत्रेण स्वार्थे अर्थात् प्रातिपदिकस्य अर्थे एव मयट् प्रत्यय दृश्यते. अतः मयट् प्रत्यये परतः
स्वादिश्व सर्वनामस्थाने इत्यनेन पूर्वस्य चिद् इत्यस्य पदसंज्ञायां सत्यं यरोनुनासिके अनुनासिको वा इत्यनेन दकारस्य स्थाने अनुनासिक आदेशः विकल्पेन प्राप्नोति अपवादत्वात् तं बाधितु प्रत्यये भाषया नित्यम् इत्यनेन वार्तिकेन नित्यं भवति इति तदेव अत्र स्वादिश्व सर्वनामस्थाने इत्यनेन पूर्वस्य चित् पदसंज्ञायां प्राप्नोति इति अस्ति महोदय अत्र अतः प्रायशः आमां आं सत्यं तदेव लिखितमस्ति तत्र पदस्य अपदान्तस्थले उदाहरणं नास्ति परन्तु तत्र प्रत्यये भाषायां नित्यं तत्र तेन तत्र मयेट् तथा मात्रच् इत्यत्र अनुनासिकसन्धिः भवति तत् समीचीनं परन्तु मया प्रश्नः समीचीनः न पृष्टः अत्र अपदान्तस्थले न प्रायशः एवं लिखितवती अपदान्त उदाहरणं न दृश्यते पदान्तस्य एव अनुनासिकत्वं भवति परन्तु अत्र परत्वं प्राप्नोति इति प्राप्यते इति लिखितं आमां समीचीनं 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 वा आमां तत्र अपदान्तस्थले उदाहरणं नास्ति वस्तुतः एवं लिखितम् आमां समीचीनं So probably this answer is also wrong. So first one is Sashti and second one, third one is Udaharanam Nasti ite uttaram. Yeah, actually I was about to ask this one. Pratyaya bhashayam nityam tad partikam I wanted to ask, but I asked in the wrong way. Yeah, astu. All right. Sagre torli ite tasya karyam vaikalpikam. आम् उत न तोर्लि इति एतद् कार्यं नित्यं भवति अनन्तरं झरो झरि सवर्णे इत्यस्य उदाहरणं किम् अत्र उदाहरणम् उत्थानम् इति उदाहरणमेकम् अनन्तरं सकारस्य बाह्यप्रयत्नाः के अत्र विवारः श्वासः अघोषः महाप्राणः अनन्तरं वाग् अरिः उत वाग्गरिः किं रूपं साधु उभयमपि अनन्तरं छत्वम् अमि इति वाच्यम् इत्यस्य वार्तिकस्य आवश्यकता का अत्र तत् श्लोकः इति उदाहरणम् अतः तत् श्लोकः इत्यस्य रूपस्य निर्माणार्थं तत्र तद्वार्तिकम् आवश्यकम् इति अर्थः सो अद्यतनसंक्षेपः टुडे वी हैव सीन द विसर्ग सन्धि प्रक्रिया in detail with the flow chart and the applicable sutras there. So total 15 sutrams we'll study one by one from the next session onwards. And today I couldn't cover these sutras, but we'll cover them in the next session. Sasashuruhu Kharavasani Visarjani Saha. Then we have seen the answer review for the Lagu Pariksha 9. So next week we'll again have the 10th Lagu Pariksha. I think we already have the list shared in the Telegram group for the syllabus. Astu, dhanyavadaha, punaha milishyamah.